ओम नमः क्रीं कालिका देवी भव नमः। प्रणाम करो। ओम नमो ब्राह्मण्यो देवाय गोवर्ण हिताय जगद्धिताय श्रीकृष्णाय गोविंदाय नमो नमः। पापहं पापकर्मणहं पापकर्म पाप संभवो त्रायमं पुण्याक्ष सर्वपाप हरो हरि। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा कमलाक्षी सहस्रदा नमस्ते। सर्वमंगल मंगल्ये शिवे सर्वार्थ साधिके शरणित्रं बके गौरी नारायणी नमस्ते। ओम कालिका देवी सुप्रसन्नो भव। एते गंधपुष्पे ओम श्री गुरुवे नमः। ओम गुरुदेव यः गच्छ यः गच्छ यः तिष्ठ यः तिष्ठ अत्राधिष्ठ स्थानं कुरु स्थान ते सुस्थिरा भव। ओम ओम गुरुदेव परमहंसाः आजमनमो गन्धमनमो पुष्पमनमो दीपं।